ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः परमपावनेऽस्मिन् भाद्रपदमासे शुक्लपक्षे दशम्यां परम एकादश्यां तिथौ सोमवासरे तदनुसारं सेप्टेम्बर मासस्य पञ्चविंशतितमे दिनाङ्के त्रयोविंशति उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं सद्ग्रन्थस्य यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। तर्हि भगवत्पादाः आत्मनः स्वरूपं वर्णयन्ति। तत्र आत्मनः यानि विशेषणानि सन्ति तानि विशेषणानि एव यदि एकवारं स्पष्टानि भवन्ति चेत् किं स्वरूपम् आत्मनः इति ज्ञातुं शक्यते। परम्परायाम् अस्माभिः अखण्डबोधं सर्वप्रकाशं सदसद्विलक्षणं नित्यं सर्वगतं सुसूक्ष्मम् अन्तर्बहिः शून्यम् अनन्यमात्मनः एवं प्रकारेण एतावन्ति विशेषणानि अस्माभिः विलोकितानि। एतैः विशेषणैः ज्ञातुं शक्यते यत् कोऽयमात्मा। इतोप्यग्रे अस्ति तर्हि अत्र एकः शब्दः अस्ति विमृत्युः। अस्माभिः यदि श्लोकानुसन्धानं क्रियते चेत् ज्ञातुं शक्यते। देहं धियं चेत् प्रतिबिम्बमेवं विसृज्य बुद्धौ निहितं गुहायां दृष्टारमात्मानमखण्डबोधं सर्वप्रकाशं सदसद्विलक्षणं नित्यं विभुं सर्वगतं सुसूक्ष्मम् अन्तर्बहिः शून्यमनन्यमात्मनः विज्ञाय सम्यक् निजरूपमेतत् पुमान् विपाप्मा विरजो विमृत्युः विशोकानन्दघनो विपश्चित् स्वयं कुतश्चिन्न बिभेति कश्चित् नान्योऽस्ति पन्था भवबन्धमुक्तेर्विना स्वतत्त्वावगमं मुमुक्षोः।
इति श्लोकत्रयस्य अस्माभिः यात्रा विधीयते। अत्र आत्मनः विशेषणानि सन्ति, आत्मा विलक्षणः अस्ति। तत्र द्वितीय श्लोके अन्तिमः शब्दः अस्ति विमृत्युः। यः एकवारम् आत्मानं जानाति सः मृत्योः मुक्तः भवति। पश्चात् कदापि तस्य जीवने मृत्युः नागच्छति। पुनरपि जननं पुनरपि मरणम् इति या यात्रा वर्तते, यात्रायामस्याम् अयं जनः मृत्योः मुक्तः भवति। मृत्योर्मा अमृतं गमय इति उपनिषदः यद्वचनमस्ति तत्सार्थकं भवति। अहं मृत्योः न बिभेमि इति स्पष्टं सिद्धं च भवति। एवं च अयं यः शब्दः अस्ति तस्य अर्थः अस्ति, मृत्यु शब्दस्य एकः अर्थः अस्ति परिवर्तनस्य सिद्धान्तः। मृत्युना किं भवति? मृत्युना परिवर्तनं भवति। कस्य परिवर्तनं भवति? शरीरस्य। एतस्य परिवर्तनशीलस्य सिद्धान्तस्य परिवर्तनं भवति। पश्चात् तत् पुनः जीवने नागच्छति। अर्थात् मरणं निश्चितमस्ति, किन्तु मरणस्य शरणं तादृशं भवतु यत् शरणम् एकवारमेव स्वीकर्तव्यं भवति। वारं वारं मरणम् इति मरणं नास्ति। मृत्युः तर्हि एकवारमेव मृत्युः। जन्म तर्हि तत्तु अस्माकम् हस्ते नास्ति इति कृत्वा परमात्मा कथयति, बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तर्हि जन्मानि परमात्मनः एव लीलायाम् अस्माकं जन्मानि भवन्ति, किन्तु मृत्युः तर्हि परमात्मा कथयति यावद् आत्मज्ञानं नास्ति तावत् मृत्योः भयं न गच्छति। मृत्योः भयं, मृत्योः बिभेमि, अत्र पंचमी विभक्ति भवति। तर्हि परिवर्तनस्य सिद्धान्तः मृत्युः। अत्र मनुष्यः यदा मुक्तः भवति तदानीं तस्य अन्तिमः मृत्युः भवति। मृत्युः शब्द पुल्लिङ्गे अस्ति, उकारान्त शब्दः अस्ति। जन्म शब्द नपुंसकलिङ्गे अस्ति, मूल शब्दः जन्मन् अस्ति। जन्म जन्मनि जन्मानि एवं रूपाणि भवन्ति। तर्हि अत्र परिवर्तनस्य सिद्धान्तः पूर्णः भवति। अर्थात् तेन मातुः गर्भपरिवर्तनं न कर्तव्यं भवति। अतः तस्मात् गर्भपरिवर्तनात् वा तस्मात् सिद्धान्तात् मुक्तः भवति। यावद् आत्मज्ञानं नास्ति तावत् कालपर्यन्तं मृत्युः अस्ति। एकवारं यदि आत्मज्ञानं भवति, आत्मनः परिचयः भवति, आत्मानुसन्धानं भवति, स्वस्वरूपानुसन्धानं भवति, तदानीं सः मुक्तः भवति। तर्हि अत्र द्वौ शब्दौ स्तः। एकः शब्दः अस्ति मुक्तः, एकः शब्दः अस्ति मृत्युः। तर्हि मृत्योः मुक्तः इति मुक्तः। द्वितीयं वारं मरणं नास्ति यस्य जीवने सः मुक्तः अस्ति। अतः बद्धपुरुषस्य यानि लक्षणानि सन्ति तद्वद् मुक्तपुरुषस्यापि लक्षणानि सन्ति। अर्थात् मुक्तपुरुषस्य लक्षणानि नाम आत्मज्ञानं प्राप्य यः गच्छति, यस्य जीवने मृत्योः भयं नास्ति सः मुक्तः। वयं न जानीमः यदस्माभिः पुनः अग्रे आगन्तव्यमस्ति वा नागन्तव्यमस्ति, किन्तु वर्तमानकाले तावत् ज्ञानमस्ति यदहं मृत्योः न बिभेमि। तर्हि अयम् एकः भावः अस्ति, इयम् एका अवस्था अस्ति, मुक्तावस्था। कदा आगच्छति? शास्त्राणि पठित्वा पठित्वा। यानि शास्त्राणि पठन्ति, ये च सिद्धान्ताः पठिताः, ते सिद्धान्ताः यदि स्थिराः भवन्ति चेत् मृत्योः भयं नास्ति चेत् मुक्तः। शास्त्राणां बहूनि प्रयोजनानि सन्ति, किन्तु तेषु प्रयोजनेषु इदमपि एकं प्रयोजनमस्ति यत् मृत्योः भयं नास्ति। श्रीमद्भागवत महापुराणे प्रथमस्कन्धे राजा परीक्षित् ऋषि शृङ्गस्य शापं प्राप्नोति। सप्तमेऽह्नि तक्षकात् ते मृत्युः।
अयं बिभेति, मया इदानीं किं कर्तव्यं, क्व गमिष्यामि, किं करिष्यामि। किन्तु सद्गुरोः कृपाप्रसादेन श्री शुकदेवस्य अनुग्रहेण 12 स्कन्धे 5मे अध्याये वा 6ठे अध्याये यदा श्री शुकदेव मुनिः अन्तिम उपदेश रूपेण ज्ञानं प्रयच्छति, पश्चात् सः राजा परीक्षित कथयति, इदानीं तक्षकः आगत्य यत्किमपि करिष्यति, मयि भीतिः नास्ति, मयि पीडा नास्ति, मयि भयं नास्ति, अहं न बिभेमि, अहं मृत्योः न बिभेमि, अहं तक्षकात् न बिभेमि, इदानीम् अहं मुक्तः। भवतां कृपा प्रसादेन इदं निर्भयत्वं मया प्राप्तमस्ति। निर्भयत्वं कदा आगच्छति? गुरोः अनुग्रहेण आगच्छति, शास्त्राणाम् अनुकम्पया आगच्छति, सेवया निष्ठया यदि शास्त्राणि अधिगतानि सन्ति चेदेव मृत्योः भयं गच्छति। उपनिषत्सु एकं वाक्यं वर्तते, आचार्यो वै मृत्युः, आचार्यो वै मृत्युः, गुरुः मृत्युः अस्ति। तर्हि अत्र प्रश्नः भवति, ओ आचार्यः मृत्युः नाम एकः समर्थः गुरुः एव मृत्योः भयात् मोचयति इति कृत्वा आचार्यो वै मृत्युः। उपनिषदः इदं वचनं वर्तते। गुरोः इदं कार्यमस्ति, शास्त्रस्य इदं कार्यमस्ति यत् यः शास्त्रं पठति, यः गुरुं सेवते, सः कदापि मृत्योः न बिभेति। मृत्योः भयं नाहं बिभेमि, अहं न बिभेमि, मृत्योः अहं न बिभेमि। तर्हि अत्र विमृत्युः इति एकः परिवर्तनस्य सिद्धान्तः। अत्र परिवर्तनं नाम शरीरस्य परिवर्तनं, मनसः परिवर्तनं, बुद्ध्याः परिवर्तनं। एवं प्रकारेण यानि परिवर्तनानि सन्ति तानि परिवर्तनानि यदि एकवारं पूर्णानि भवन्ति, पश्चात् सः मुक्तः। तावत् कालपर्यन्तं मृत्युः अस्ति। यदि एकवारं मनुष्यः अनन्तस्य अनुभवं करोति, विशिष्टाम् अनुभूतिं प्राप्नोति, एवं च जन्मनः ये सिद्धान्ताः सन्ति तान् सिद्धान्तान् जानाति चेत् मृत्योः न बिभेति। जीवनस्य रहस्यं जानाति। तर्हि प्रश्नः भवति, जीवनस्य रहस्यं किम्? जीवनस्य रहस्यं नाम किम्? जीवनस्य रहस्यं नाम आत्मनः ज्ञानम्। इदमेव रहस्यमस्ति, आत्मरहस्यम्। जीवनस्य रहस्यं नाम आत्मरहस्यम्। यदि आत्मनः परिचयः भवति, आत्मनः स्वरूपं स्पष्टं भवति, पश्चात् सः कदापि मृत्योः न बिभेति। अतः अत्र उक्तम्, अयं परिवर्तनस्य सिद्धान्तः यः अस्ति, यः मनुष्यः मृत्योः मुक्तः भवति। मुक्तः नाम संसारात् मुक्तः भवति, शरीरात् मुक्तः नास्ति। कदाचित् द्वितीयं शरीरम् आगच्छति, किन्तु शरीरस्य अन्तिमः परिणामः यः अस्ति, अर्थात् मृत्युः, तस्य मृत्योः त्यागः एव त्यागः अस्ति। अस्माभिः वक्तव्यं भवति, इतः परं मम कदापि मृत्युः नास्ति, इतः परं नास्ति। तथा नास्ति यदि ये अन्तिम श्वासाः सन्ति, तेषां श्वासानां तेषां प्राणानां गमनम् एव मृत्युः अस्ति। मनुष्यः यदा जीवति तदानीमपि सः वक्तुं शक्नोति, यदि इतः परं मम मृत्युः नास्ति, अयम् अन्तिमः मृत्युः अस्ति। कया रीत्या वक्तुं शक्नोति? यदा तत्र उपनिषत्सु उक्तं वर्तते, स आत्मवित् तरति लोकांस्तारयति। यः भक्तः भवति सः एतादृशः भवति। एवं च यः आत्मवित्, यः ज्ञानी भवति, सः एतादृशं वक्तुं शक्नोति। नारद भक्तिसूत्रे अपि आगच्छति, एवं च उपनिषत्सु अपि आगच्छति, तरति लोकांस्तारयति। तर्हि मृत्युं तीर्त्वा अमृतत्वं प्राप्तव्यमस्ति। तर्हि अमृतत्वं नाम आत्मज्ञानं। समुद्रमथनात् यदमृतं निर्गतं तदमृतम् अस्माभिः प्राप्तव्यमिति न। अमृतशब्दस्य एकः अर्थः भवति आत्मज्ञानम्, अमृतस्य एकः अर्थः भवति मोक्षः। तर्हि एवं प्रकारेण अत्र अमृतप्राप्तिः नाम आत्मज्ञानप्राप्तिः, आत्मबोधः, एतादृशः अपि एकः सिद्धान्तः, एकः अर्थः वर्तते।
पश्चात् एकः शब्दः वर्तते विशोकः। श्लोके अग्रे शब्दः अस्ति विशोकः। एकोऽपि मनुष्यः तादृशः नास्ति यः मनुष्यः कदाचित् स्वजीवने शोकग्रस्तः न भवति, शोकं न प्राप्नोति। अर्जुनः भगवतः सन्निधौ स्थितः अस्ति, तथापि सः शोकग्रस्तः अस्ति चेत् अस्माकं पुरस्तात् तु प्रत्यक्षरूपेण कदाचित् परमात्मा न स्थितः, तर्हि अस्माकं स्थितिः तु शोकग्रस्ता शोकपूर्णा भवितुमर्हति। किन्तु यदि शास्त्राणि अस्माभिः उपासितानि, सेवितानि, आश्रितानि, स्वीकृतानि चेत् तत्र पुनः शोकः न भवति। न तत्र शोकः न जरा न मृत्युः। इदं वर्णनमस्ति श्रीमद्भागवत महापुराणे द्वितीय स्कन्धे स्वर्गस्य वर्णने आगच्छति अयं श्लोकः। यत्र शोकः नास्ति, मृत्युः नास्ति, भयं नास्ति। किन्तु कालक्रमेण यदा पुण्यानि क्षीणानि भवन्ति चेत् पुनः स एव इन्द्रः पादप्रहारं कृत्वा कथयति इदानीं गच्छतु पुनः भूतलम्। अतः यः मनुष्यः स्वर्गकामनां करोति तस्य अर्थः भवति तस्य पुनः पतनमस्ति भूतले। अभिलाषा कर्तव्या अस्ति चेत् मोक्षस्य कर्तव्या, अभिलाषा कर्तव्या अस्ति चेत् वैकुण्ठस्य कर्तव्या, अभिलाषा कर्तव्या अस्ति चेत् गोलोकस्य कर्तव्या, अभिलाषा कर्तव्या अस्ति चेत् मुक्तेः कर्तव्या। स्वर्गस्य अभिलाषा कदापि न कर्तव्या, कारणं स्वर्गे तु यावत् पुण्यानि सन्ति तावदेव इन्द्रः स्वीकरोति। पश्चात् कानिचित् पुण्यानि अवशिष्टानि भवन्ति, तत्पूर्वमेव पुनः इन्द्रः प्रेषयति मृत्युलोकम्, यत् पुनः गच्छतु। सर्वाण्यपि पुण्यानि क्षीणानि न भवन्ति, कानिचित् पुण्यानि अवशिष्टानि भवन्ति। तस्मिन्नवसरे एव सः कथयति यदिदानीं गच्छतु तव कार्यकालः सम्पन्नः अत्र स्वर्गे। अतः स्वर्गस्य अभिलाषा न कर्तव्या, कारणं पतनं तु तत्रापि अस्ति, स्वर्गेऽपि पतनमस्ति। अतः तत्रापि अस्माभिः अभिलाषा न कर्तव्या इति उक्तं वर्तते। तत्रापि अभिलाषा न कर्तव्या। अब्धौ विधौ वधुमुखे फणिनां निवासे स्वर्गे सुधा वसति वै कवयो वदन्ति, स्वर्गे सुधा वसति वै मुनयो वदन्ति, क्षारात् क्षयात् पतिमृतेः पतनात् भयाच्च कंठे सुधा वसति वै भगवज्जनानाम्। एतादृशः एकः अयं श्लोकः अस्ति हरिनामामृते। तर्हि समुद्रे अमृतं नास्ति, चन्द्रमसि अमृतं नास्ति, वधुमुखे अमृतं नास्ति। एवं च केचन सर्पाः यथा विषयुक्ताः भवन्ति तद्वत् तत्रापि अमृत, यत्र विषं भवति तत्र अमृतमपि भवति इति कृत्वा तत्रापि अमृतं नास्ति। फणिनां निवासे केचन कथयन्ति स्वर्गे अमृतम् अस्ति, स्वर्गे सुधा वसति वै मुनयो वदन्ति कवयो वदन्ति, विरलाः वदन्ति यत् स्वर्गे सुधा अस्ति। कुत्रापि सुधा नास्ति। कुत्र सुधा अस्ति? सुधा नाम अमृतम्, पीयूषम्। कुत्र अस्ति? कंठे सुधा वसति वै भगवज्जनानाम्। ये भगवद्भक्ताः सन्ति, भगवद्गुणानुवादं कुर्वन्ति, शास्त्राणि वदन्ति, शास्त्राणि येन आश्रितानि सन्ति, तर्हि तत्र सुधा वसति। कंठे सुधा वसति वै भगवज्जनानाम्। ये भगवज्जनाः सन्ति अर्थात् भगवद्भक्ताः सन्ति, तेषां कंठे सुधा अस्ति। तस्याः सुधायाः पानं कृत्वा मोक्षलाभः। नान्यथा सर्वत्र शोकः अस्ति। शोकः कुत्र नास्ति? सर्वत्र अस्ति। यत्र श्लोकः अस्ति तत्र शोकः नास्ति, अन्यथा सर्वत्र शोकः अस्ति। शोकः श्लोकत्वमागतः इति वाल्मीकि रामायणे वाल्मीकि महर्षेः शोकः एव श्लोकत्वं प्राप्नोति। शोकः तत्रापि वर्तते यत्र शोकः अस्ति, किन्तु यत्र करुणरसः अस्ति तत्र शोकः श्लोकत्वं प्राप्नोति। अत्र उक्तं विशोकः, विनिर्गतः, विशेषतया निर्गतः शोकः इति विशोकः। यदा शोकमुक्तः भवति, अयं देहः, इदं मनः, इयं बुद्धिः, एतत् त्रयमपि
पुनर्जन्मनः कारणं वर्तते। देहः अपि पुनर्जन्मनः कारणमस्ति, मनः अपि पुनर्जन्मनः कारणमस्ति, बुद्धिः अपि पुनर्जन्मनः कारणमस्ति। अतः देहविषये किमपि ज्ञेयं नास्ति, मनसः विषये किमपि ज्ञेयं नास्ति, बुद्ध्याः विषये किमपि ज्ञेयं नास्ति। यदि ज्ञेयं तत्त्वमस्ति चेत् आत्मतत्त्वमस्ति। आत्मतत्त्वमस्ति। आत्मानं विद्धि इति उक्तम्। स्वशरीरं विद्धि, स्वमनः विद्धि, स्वबुद्धिं विद्धि, एतादृशम् उपनिषत्सु नागतं वर्तते। आत्मानं विद्धि, आत्मा वारे द्रष्टव्यः, देहो वा द्रष्टव्यः, मन्तव्यः, निदिध्यासितव्यः इति न उक्तम्। मन वा द्रष्टव्यं, निदिध्यासितव्यं, चिन्तनीयमिति न उक्तम्। मनः श्रोतव्यमिति न उक्तम्। बुद्धिः मंतव्या, श्रोतव्या, निदिध्यासितव्या इति न उक्तम्, किन्तु आत्मानं विद्धि। तर्हि उपासना कर्तव्या अस्ति, चिन्तनं कर्तव्यमस्ति चेत् आत्मनः चिन्तनं कर्तव्यमस्ति। एवं प्रकारेण त्रयाणामपि बोधः व्यर्थः अस्ति। अत्र त्रयाणामपि बोधः नाम मनसः अपि बोधः आवश्यकः नास्ति, बुद्ध्याः अपि बोधः आवश्यकः नास्ति, शरीरस्यापि बोधः आवश्यकः नास्ति, किन्तु आत्मनः बोधः आवश्यकः वर्तते इति कृत्वा आत्मबोधः विषये बहुधा भगवत्पादैः उक्तमस्ति। अस्माकं शास्त्रेषु अपि उपनिषत्सु अपि यस्य विषयस्य अधिका चर्चा कृता वर्तते सः विषयः अस्ति आत्मा। अयं सार्धद्वि अक्षरात्मकः शब्दः आत्मा महत्वपूर्णः शब्दः अस्ति। एतस्य शब्दस्य उपासनायाम् एव शास्त्राणि रचितानि सन्ति तस्मिन् तस्मिन् समये महापुरुषैः। अतः यावत् कालपर्यन्तम् आत्मबोधः न भवति तावत् कालपर्यन्तं विक्षेपः भवति। विक्षेपः भवति नाम नूतनानि नूतनानि शरीराणि धृत्वा पुनः भूतलम् आगन्तव्यं भवति। अयमेव विशोकः। सर्वाधिकः सर्वोत्कृष्टः शोकः कः? पुनः पुनः अत्र आगन्तव्यं भवति इति शोकः। यावद् मुक्तिः नास्ति तावद् मृत्युः अस्ति, यावद् मृत्युः अस्ति तावत् शोकः अस्ति। अतः शुद्ध ब्रह्मणः परमात्मनः अखण्ड बोधः निर्मलतया जीवने कस्यचित् कृपया अयं बोधः न भवति तावत् कालपर्यन्तम् इयं यात्रा वर्तते। कश्चिदेकः समर्थः महापुरुषः अत्र कृपां कृत्वा यदि सः इच्छति चेत् मृत्योः तारयति। मृत्योः तारयति। अत्र मृत्योः नाम पंचमी एकवचनमस्ति। मृत्योः तारयति, मरणात् मोचयति, मरणस्य मरणं करोति। मृत्योः मृत्युः स एव मृत्युः, नान्यथा। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येथे न त्वं शोचितुमर्हसि। मृत्योः मृत्युः, मरणस्य मरणम् इति मुक्तिः। इयं यात्रा कर्तव्या वर्तते। पश्चात् अग्रिमः शब्दः अस्ति आनन्दघन। आनन्दघन शब्दः अस्ति। आनन्दघनः, आनन्दघन शब्दस्य अर्थः अस्ति यत्र क्षणमपि दुःखं न तिष्ठति तादृशी अवस्था आनन्दघनः। परमात्मा अस्ति, सदा सर्वदा आनन्दमूर्तिः अस्ति, तस्य परमात्मनः एव वयम् अंशभूताः इति कृत्वा आनन्दः अस्मासु अपि वर्तते, किन्तु अस्मासु स्थितः आनन्दः खण्डितः अस्ति। परमात्मनि स्थितः आनन्दः अखण्डितः अस्ति। तर्हि तस्य अखण्डस्य आनन्दस्य अस्माकं भारतीय परम्परायां पुनीत महाराजाः सञ्जाताः सन्ति, महापुरुषाः। एतेषां जीवनं यदि एकवारं पठ्यते चेत् ज्ञातुं शक्यते बाल्यावस्थायां कीदृशी स्थितिः आसीत्। रेलस्थानकं गत्वा तत्र परिश्रमं कृत्वा जनानां भारं मस्तिष्के स्वीकृत्य धनोपार्जनं कर्तुं सः प्रवृत्तः जातः। बहुकालः यापितः। पश्चात् तेन विचारितम् इदं जीवनं जीवनं नास्ति, अतः अहं मृत्युम् इच्छामि। अतः सः मरणाय गच्छति, किन्तु परमात्मनः काचित् लीला वर्तते, इच्छा अस्ति इति कृत्वा मरणाय प्रयासः कृतः, किन्तु न मृतः। पश्चात् तेन ज्ञातं यद् मरणाय प्रयासः कृतः तथापि मरणं नागतम्,
इत्यस्य अर्थः अस्ति यत् परमात्मा किमपि कारयितुम् इच्छति मत्तः, नान्यथा तेन स्वीकृतः स्यात्। मया उत्तमः प्रयासः कृतः मरणाय, एवमेव विचारः कृतः इति नास्ति, अपि तु प्रयासः कृतः, उत्तमतया प्रयासः कृतः, तथापि सः मरणं न प्राप्नोति। पश्चात् सः विचारयति, इदानीम् ईश्वरेण किमपि निर्मितं स्यात्, किमपि साधितं स्यात्, कल्पितं स्यात्, यत् कार्यं मत्तः भवेत्। पश्चात् सः अग्रे गत्वा पुनीत महाराजः सञ्जातः। अखण्डानन्द इति एका पत्रिका वर्तते। पुराकाले जनकल्याणमपि एका पत्रिका आसीत् गुर्जरभाषायां। भूलो भले बीजू बधू माँ बाप ने भूलशो नहीं, एतद्यत् भजनमस्ति, या स्तुतिः अस्ति, मातृपितृवन्दना यत्र अस्ति, एतस्य निर्माणं पुनीत महाराजैः कृतमस्ति। पश्चात् सः ज्ञातवान् यदि ईश्वरः किमपि इच्छति, मया अत्र आगत्य किमपि कर्तव्यमस्ति, तद् न कृतमस्ति इति कृत्वा मरणं नास्ति। तावत् कालपर्यन्तं शरीरात् प्राणाः न गच्छन्ति, यावत् कालपर्यन्तं ईश्वरेण यदर्थं प्रेषिताः तत् कार्यं न्यूनातिन्यूनं न भवति तावत्। सर्वेपि जनाः तादृशाः न भवन्ति, यैः स्वजीवने एतादृशं किमपि लक्ष्यं प्राप्तं स्यात्, विचारितं स्यात्, कल्पितं स्यात्, साधितुं स्यात्, एवं च पुनः लक्ष्य प्राप्त्यै प्रतिदिनं तस्मिन् क्षेत्रे तस्य प्रवासः स्यात्। वयं सर्वेपि प्रवासिनः, किन्तु केचन प्रवासिनः तादृशाः सन्ति येषां लक्ष्यं निर्धारितं वर्तते, तस्यां दिशि एव प्रवासः अस्ति। केचन एवमेव कालयापनं कृत्वा दिनानि यापयन्ति, किन्तु प्रवासिनः सन्ति, किन्तु कुत्र गच्छन्ति ते न जानन्ति। चलित्वा केचन गच्छन्ति, किन्तु केचन जानन्ति कुत्र गच्छन्ति भवन्तः, तर्हि ते वदन्ति इदानीं वयं तत्र अम्बाजीनगरं गच्छामः, भाद्रपदपूर्णिमायाः तत्र महोत्सवः विशिष्टः भवति इति कृत्वा चलित्वा तत्र गम्यते। अन्येपि केचन चलित्वा गच्छन्ति, कश्चित् पृच्छति कुत्र गच्छन्ति भवन्तः, न जानीमः, अयं मार्गः यत्र गच्छति तत्र गच्छामः। लक्ष्यरहिताः, हेतुरहितत्वं गमनं, तेषां गतिः नास्ति। अतः यैः लक्ष्यं प्राप्तमस्ति ते गच्छन्ति, ते प्रवासिनः सन्ति, ते जानन्ति मया चलित्वा कुत्र गन्तव्यमस्ति, मदीयं लक्ष्यं किम्, मम प्रवासः कुत्र पूर्णः भविष्यति, तर्हि सः जानाति अत्र पूर्णः भविष्यति। शास्त्राणि पठित्वापि यदि अस्माभिः लक्ष्यं न साध्यते, यद् मृत्युं तीर्त्वा मया गन्तव्यमस्ति चेत् प्रवासः नास्ति। अस्माकं जीवनस्य इदानीम् इदं लक्ष्यं वर्तते। विवेकचूडामणिं पठित्वा उपनिषदाम् आश्रयं कृत्वा शास्त्राणि अधीत्य अस्माभिः अयम् एकः उत्तमः प्रयासः कर्तव्यः भवति। इदम् एकं लक्ष्यम् अस्माभिः साधनीयं भवति, यदि इतः परं मम मृत्युः नास्ति। आनन्दघनः इति शब्दः, अर्थात् यस्य जीवने दुःखं नास्ति। संसारे स्थितिः अस्ति इति कृत्वा आगच्छति, किन्तु तद् दुःखं, यद् दुःखम् आगतं तद् दुःखं स्वीकर्तव्यं वा न स्वीकर्तव्यम् इति तु अस्मासु आधारः वर्तते। यदि वयम् इच्छामः यद् दुःखं स्वीकर्तव्यं चेत् दुःखिनः भवतु, दुःखमागतं किन्तु अहं न स्वीकरोमि। दुःखमपि वदति अहम् आगतम्, अहं दुःखम्, अहम् आगतम्। अस्माभिः उच्यते आगमनं विहितं चेत् भवतु, किन्तु अहं न स्वीकरोमि। जगति बहवः जनाः सन्ति, सर्वैः जनैः सह अस्माकं सम्पर्कः नास्ति। केन जनेन सह सम्पर्कः स्थापनीयः, रक्षणीयः, आधारः अस्मासु वर्तते। तत् जीवने अपि बहूनि दुःखानि सन्ति, किन्तु तानि दुःखानि स्वीकर्तव्यानि न वा न स्वीकर्तव्यानि इति तु आधारः अस्मासु वर्तते। अतः निर्णयः तादृशः कर्तव्यः भवति यत्र दुःखं न वसति तत्र आनन्दः वसति, तर्हि दुःखं न स्वीकर्तव्यम्। एवं प्रकारेण दुःखरहिता या स्थितिः वर्तते सा स्थितिः आध्यात्मिकी स्थितिः, सा स्थितिः अपरोक्षानुभूतिः स्थितिः। दुःखम् अस्ति, संसारः दुःखालयः, दुःखालयम शाश्वतम् इति उक्तं भगवद्गीतायाः वचनं। स्वयं भगवान् वदति संसारे दुःखानि सन्ति, किन्तु तैः दुःखैः दुःखित्वं भवितव्यं वा न,
अयं तु आश्रयः, अयं तु आधारः त्वयि वर्तते। यदि त्वम् इच्छसि चेत् दुःखी, यदि त्वम् नेच्छसि चेत् सुखी, आनन्दघने त्वम्। परमात्मा कथयति, अर्जुनः अपि दुःखी अस्ति। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। अत्र मा शुचः इत्यत्र शोकग्रस्तः त्वमसि। प्रथमे अध्याये भगवद्गीतायाः प्रथमे अध्याये अर्जुनः विषादग्रस्तः एव अस्ति, शोकग्रस्तः एव अस्ति। स्वयं परमात्मा सन्मुखे स्थितः अस्ति, तथापि शोकः अस्ति, तथापि दुःखम् अस्ति चेत् अस्माकं तु का कथा, का स्थितिः? स्थितिः तादृशीरेव वर्तते, यादृशी स्थितिः अर्जुनस्य आसीत्। किन्तु यथा भगवतः उपदेशेन सः शोकमुक्तः जातः, तद्वत् शास्त्राणाम् अध्ययनेन, निष्ठया, सेवया, श्रवणेन, चिन्तनेन, निदिध्यासनेन, अनेन ज्ञानेन, शुद्धज्ञानेन, आत्मज्ञानेन, दृढनिर्णयेन, शिवसङ्कल्पेन वयमपि शोकमुक्ताः भवितुमर्हाः। अस्माकमपि स्थितिः तादृशी भवति, भविष्यति च। अतः अत्र अस्माभिः चिन्ता कर्तव्या नास्ति, अपि तु चिन्तनं कर्तव्यमस्ति इति कृत्वा इयम् आध्यात्मिकी स्थितिः वर्तते, अपरोक्षानुभूतिः। यथा इयम् एका एव अवस्था वर्तते, या दशा, या स्थितिः वर्तते आध्यात्मिकी, सैव स्थितिः वर्तते अपरोक्षानुभूति। इयम् एका अवस्था अस्ति। अध्यात्मशब्दः अस्माभिः श्रुतः, किन्तु अध्यात्मशब्दस्य अर्थः तादृशः न भवति यत् भालप्रदेशे तिलकं कृत्वा, काषाय वस्त्राणि धृत्वा, मन्दिरं गत्वा, रुद्राक्षमालां धृत्वा, शरीरे भस्मलेपनं कृत्वा, भगवतः नामोच्चारणपूर्वकम् उच्चैः नामोच्चारणं कृत्वा अटनं भ्रमणम्, इयम् आध्यात्मिकी स्थितिः। एतादृशमपि नास्ति यद् एकस्मिन् कोणे स्थित्वा ध्यानपरायणता आगच्छति चेत् इयम् आध्यात्मिकी स्थितिः। इयम् एका अवस्था अस्ति। बाह्यचिह्नानि न सन्ति अध्यात्मनः। आभ्यन्तरित जगति यदि किमपि परिवर्तनम् आगच्छति, तेन परिवर्तनेन या दशा, या स्थितिः निर्मिता भवति, तस्य अर्थः अस्ति आध्यात्मिकता। इयम् एका दशा वर्तते, इयम् एका अवस्था अस्ति। अध्यात्ममार्गे प्रवृत्तस्य बाह्यचिह्नानि न द्रष्टव्यानि भवन्ति, आभ्यन्तरचिह्नानि द्रष्टव्यानि भवन्ति। अतः आध्यात्मिकमार्गः वा अध्यात्ममार्गः इयम् एका अवस्था वर्तते। अपरोक्षानुभूतिः इयमपि एका अवस्था अस्ति। तत्र शरीरं न द्रष्टव्यं, मनः न द्रष्टव्यं, बुद्धिः अपि न द्रष्टव्या। कारणम् अध्यात्ममार्गे एतेषां त्रयाणामपि अपूर्णता अस्ति। शरीरमपि अध्यात्ममार्गे पूर्णं योगदानं दातुं न शक्नोति, साहाय्यं कर्तुं न शक्नोति, तस्य किमपि तत्र कार्यं नास्ति। मनसः अपि तथैव स्थितिः, बुद्ध्याः अपि तथैव स्थितिः। तत्र अपूर्णता वर्तते एतेषां। शरीरं पूर्णं नास्ति, मनः पूर्णं नास्ति, बुद्धिः पूर्णा नास्ति, आत्मा पूर्णा अस्ति इति कृत्वा अध्यात्ममार्गे पृष्ठे स्थितः शब्दः अस्ति आत्मा। अध्यात्म, आत्मनि अधितिष्ठति इति अध्यात्म। तर्हि अध्यात्ममार्गः इति एकः अवस्थामार्गः वर्तते। अत्र अनुभवः कर्तव्यः भवति, अनुभूतिः काचित् कर्तव्या भवति। इयम् एका दशा वर्तते, इयम् एका स्थितिः वर्तते। एकान्ते अपि एतद् भवति, समूहे अपि भवति, किन्तु तत्र बाह्यजगतः कोऽपि प्रभावः नास्ति। बाह्यजगतः कानिचन अपि लक्षणानि, चिह्नानि च न सन्ति। सा एका दशा वर्तते, अवस्था अस्ति। यस्याः दशायाः, यस्याः अवस्थायाः केवला एका अनुभूतिः कर्तव्या भवति, सा अनुभूतिः आभ्यन्तरजगति भवति, न तु बाह्यजगति। अतः इयम् एका दशा। अत्र अयं दशा, अयम् अवस्था यदा आगच्छति तदानीं मनुष्य आनन्दघन इत्यस्य शब्दस्य बोधं प्राप्नोति। अनेन सः प्रबुद्धः भवति। आनन्दघन शब्दः तादृशः वर्तते, यस्य शब्दस्य चर्चायां वयं स्मः, यत्र विशुद्ध आनन्दः अस्ति। विशुद्ध आनन्दः, अहं मया सह अस्मि, एतस्य आनन्दः इति आनन्दघनः। अहं मया सह अस्मि, एतादृशस्य आनन्दस्य अत्र काचित् चर्चा कृता वर्तते। अहं मया सह अस्मि, एतस्य आनन्दः। जगता सह अस्माकं सम्पर्कः भवति, कुत्रचित् आनन्दः भवति, कुत्रचित् शोकः भवति। किन्तु यदा अस्माकं स्थितिः अस्माभिः सह एव भवति, तदानीं विशिष्टा स्थितिः, विशिष्टा दशा, विशिष्टा अवस्था
इति अत्र कल्पितं वर्तते। अतः अयं विशुद्ध आनन्दः, अत्र निरपेक्ष आनन्दः अस्ति। अपेक्षारहितस्य आनन्दस्य अत्र वर्णनं वर्तते। किमपि प्राप्यते पश्चात् आनन्दः भवति इति सापेक्ष आनन्दः, किन्तु अत्र निरपेक्ष आनन्दः, अभावेपि आनन्दः। किमपि नास्ति तथापि आनन्ददशायां, यथा श्रीमद्भागवत महापुराणे पंचमस्कन्धे जडभरतः अस्ति। सर्वं त्यक्त्वा, केचन जनाः तादृशाः भवन्ति ये स्वजीवने किमपि प्राप्य अपि आनन्दं न कुर्वन्ति। केचन महापुरुषाः तादृशाः भवन्ति ये सर्वं त्यक्त्वापि आनन्दम् अनुभवन्ति। प्रापणे आनन्दः नास्ति, प्राप्तुम् आनन्दः नास्ति, प्राप्त्यानन्तरम् आनन्दः अस्ति इति न, त्यक्त्वापि आनन्दः वर्तते। त्यागी पुरुषः आनन्ददशायां भवति। कदाचित् संसारस्य सकलमपि सुखम् अस्ति किन्तु आनन्दः नास्ति। एवञ्च संसारस्य एकमपि सुखं नास्ति तथापि आनन्ददशायां वर्तते। इति कृत्वा अयम् आत्मनः एका अवस्था अस्ति। आनन्दः अर्थात् किम्? आत्मनः एका उत्कृष्ट अवस्था अर्थात् आनन्दः, विशुद्ध आनन्दः, निरपेक्ष आनन्दः इति अत्र उक्तं वर्तते। अत्र आनंद घन शब्दस्य अयं चर्चा वर्तते। अयं बहु दीर्घः विषयः, आनन्दस्य विषयः, किन्तु अनुभूतेः विषयः, अवस्थायाः विषयः, दशायाः विषयः। तर्हि अत्र उक्तम्, अत्र शरीरस्यापि आवश्यकता नास्ति, मनसः अपि आवश्यकता नास्ति, बुद्ध्याः अपि आवश्यकता नास्ति। यः एकवारम् आत्मतत्त्वं जानाति पश्चात् सः आनन्ददशाम् अनुभवति। एतादृशी अत्र स्थितिः काचित् वर्णिता वर्तते। भवतु अयं विषयः अत्र पूर्णतां न गच्छति, किन्तु अस्माभिः एतस्मिन् विषये इतोपि चर्चा कर्तव्या वर्तते। आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन न बिभेति कदाचन इति तैत्तरीयोपनिषदि वारद्वयं वर्तते। इति कृत्वा एतस्य शब्दस्य, एतस्याः अवस्थायाः किमपि वैशिष्ट्यं माधुर्यं तु स्यादेव, तत्र नास्ति शङ्का, किन्तु कालरक्षणमपि अस्माभिः कर्तव्यम् इति कृत्वा अयं जनः अत्रैव पुनः द्वाभ्यां श्लोकाभ्यां धन्यवादपुरस्सरम् अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।